अथ ईशावास्य उपनिषद। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्ति। ईशावास्यमिदग् सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन पुञ्जे धामाकृतः कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जुजे विषयच्छतग् समा एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे असूया नाम ते लोका अन्धेन तमसा वृता सागंस्ते प्रेत्याभिगच्छन्ति ये के चात्मानो जना अने जदेकं मनसो जवीयो नैनद्देवा आप्नुवन् पूर्वमर्षद तद्धावतो ज्ञानत्येति तिष्ठत्तस्मिन्नपो मातरिष्वा दधाति तदेजति तन्नेजति तद्धूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य पाह्यत यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानत तत्र को मोहः कशोक एकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायमव्रणमस्ताविरग्शुद्धमपापविद्धम् कविर्मनीषी परिभू स्वयं भूर्याथा तद्यथोऽर्थान् व्यददाच्छाश्वतेभ्यः समाभ्य अन्धन्तमप्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोयवु विद्यायागरता अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीराणां येनस्तद्विचक्षिरे विद्याञ्च विद्याञ्च यस्तद्वेदोभयज्ञसः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते अन्धन्तमप्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोयवु सम्भूत्यागरता अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणां येनस्तद्विचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदोभयज्ञसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पोषन्नपावृणु सत्यधर्माय दृष्टये पोषन्नेकर्षे यमसूर्यप्राजापत्यव्योहरश्मीं समूहते जो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनिलममृतमथेदं भस्मान्तकशरीरम् ॐ क्रतो स्मर कृतज्ञ स्मर क्रतो स्मर कृतज्ञ स्मर अग्ने नयसुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान् ते नम उक्तिं विधेम ॐ शान्तिः शान्तिः शान्तिः।